தென்னாடுடைய சிவனே போற்றி எந்நாட்டவர்க்கும் இறைவா போற்றி வசிஷ்ட முனிவர் அருளிய தொழில் வளம் பெற்று செல்லும் செழிக்க வேண்டி தாரித்ரதுக்கதனாய சிவசோத்ரம் விஸ்வேஸ்வராய நரகார்ணவதாரனாய கர்ணாமிரதாய சசிசேகரதாரணாய கர்பூர காந்திதவளாய ஜடாதராய दारिद्र्यदुःखदहनाय नमः शिवाय गौरीप्रियाय रजनीसकलाधराय कालान्धकाय भुजकादिपकङ्कणाय गङ्गाधराय गजराजविमर्तनाय दारिद्र्यदुःखदहनाय नमः शिवाय भक्तिप्रियाय भवरोहभयाभहाय उक्राय दुर्गभवसागराय धारणाय ज्योतिर्मयाय गुणनामसुन्दृद्याय दारिद्र्यदुःखदहनाय नमः शिवाय सर्माम्बराय सवभस्मविलेपनाय बालेक्षणाय मणिकुण्डलमण्डिताय मञ्जीरपादयुगलाय जडाधराय दारिद्र्यदुःखदहनाय नमः शिवाय पञ्चादनाय फणिराजविभूषणाय हेमांसुकाय भुवनत्रयमण्डिताय आनन्दभूमिवरदाय दमोमयाय दारिद्र्यदुःखदहनाय नमः शिवाय भानुप्रियाय भवसागरधारणाय कालान्धकाय कमलाचलनपूजिदाय नेत्रत्रयाय शुभलक्षणलक्षिदाय दारिद्र्यदुःखदहनाय नमः शिवाय रामप्रियाय रघुनाथवरप्रदाय नागप्रियाय नागार्णवधारणाय पुण्येषु पुण्यपरिदाय सुरार्चिदाय तारित्र्यदुःखदहनाय नमः शिवाय मुक्तेश्वराय बलदाय गणेश्वराय गीतप्रियाय वृषभेश्वरवाहनाय मादङ्गवसनाय महेश्वराय तारित्र्यदुःखदहनाय नमः शिवाय वसिष्ठेन घृतं स्तोत्रं सर्वरोहनिवारणं सर्वसम्वत्तरं चीक्रं बुत्रपौत्राभिवर्धनं त्रिसन्त्यं यबडे नित्यं स हि स्वर्गमवाप्नुयात् इरवा वेण्डुदल्यन्कडन् निरैवेटुदल् उन्कडन् திருச்சிற்றம்பலம் தென்னாடுடைய சிவனே போற்றி இந்நாட்டவர்க்கும் இறைவா போற்றி